श्रीगणेशाय नमः। अथ श्री दशरथकृतं शनि स्तोत्रम्। अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री शनि वज्रपञ्जर कवचम्। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वाङ्गे ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः।
नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः शनिदेवाय नमः। अथ श्री हनुमत् कवचम् गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वाल्खिल्यादयो देवा सदेवौघा महर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहं शेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओं विनियोगः ओं अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रका इति कवचं बलवानिति योनिः दंष्टायुधेति अस्त्रं हृदयादिन्यासः अञ्जनासूनवे नमः इति हृदये रुद्ररूपाय नमः शिरसे स्वाहा वायुसुतायेति शिखायै वषट् अग्निगर्भाय नमः कवचाय हुं रामदूताय नमः नेत्रत्रयाय वषट् ब्रह्मास्त्रस्तम्भनायेति अस्त्राय फट् ध्यानं
ध्यायेद्बालदिवाकरद्युतिनिभां देवारिदर्पापहां देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृताम् प्राच्यां वज्रतनुः पातु आग्नेयामग्निनाजितः याम्यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैररित्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशसं पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः मन्त्रः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पात्विप्रकरणस्यास्तथाक्षिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाग्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजिनः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्षः पात्वस्म वक्षघ्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरू पात्वहितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाभयध्वंसी रोमकूपानि पातु मे अह्नि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामिह मुनीश्वर हनुमद्देवाय नमः। अथ श्री गंगा स्तोत्रम्। श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितं
पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमं मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां शकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्ये संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं। अथ श्री दशरथकृतं शनि स्तोत्रम्। अस्य श्री शनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टोपछन्दः शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री शनि वज्रपञ्जर कवचम्। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः।
ऋष्यादिन्यासः श्रीकश्यपऋषये नमः। शिरसि अनुष्टुप् छन्दसि नमः। मुखे श्रीशनैश्चरदेवतायै नमः। हृदि श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगाय नमः। सर्वाङ्गे ध्यानम् नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। शनिदेवाय नमः। अथ श्री हनुमत् कवचम्। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वाल्खिल्यादयो देवा सदेवौघामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकम्। हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम्। अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं। त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं। विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात्। एवं ब्रह्मात्मजं ब्रह्मन् नेतावत् कथयस्व नः। कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं। सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः। श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहं शेषतः।
शृणुध्वं हि यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच हरिः ओं विनियोगः। ओं अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रका इति कवचं बलवानिति योनिः दंष्टायुधेति अस्त्रं हृदयादिन्यासः अंजनासूनवे नमः इति हृदये रुद्ररूपाय नमः शिरसे स्वाहा वायुसुतायेति शिखायै वषट् अग्निगर्भाय नमः कवचाय हों रामदूताय नमः नेत्रत्रयाय वषट् ब्रह्मास्त्रस्तंभनायेति अस्त्राय फट् ध्यानं ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतां प्राच्यां वज्रतनुः पातु आग्नेयामग्निनाजितः याम्यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैररित्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः मन्त्रः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पात्विप्रकरणस्यास्तथाक्षिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाग्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजिनः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्षः पात्वस्म वक्षघ्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरू पात्वहितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाभयध्वंसी रोमकूपानि पातु मे अह्नि पात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः
तत्फलं पुरतः सर्वं वक्ष्यामिह मुनीश्वर। हनुमद्देवाय नमः। अथ श्री गंगा स्तोत्रम्। श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवरां ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितं पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमं मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां शकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्यसंयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीम्। अथ श्री दशरथकृतं शनि स्तोत्रम्। अस्य श्री शनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चरप्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्यजुः साममूर्तिस्तस्मै
तस्मै नमः श्रीरविनन्दनाय सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री शनि वज्रपञ्जर कवचम्। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वाङ्गे ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। शनिदेवाय नमः। अथ श्री हनुमत् कवचम्। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वाल्खिल्यादयो देवा सदेवौघा महर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकम्। हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम्। अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं। त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभम्।
विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभम् सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच हरिः ओं विनियोगः ओम अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्री हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रका इति कवचं बलवानिति योनिः दंष्टायुधेति अस्त्रं हृदयादिन्यासः अञ्जनासूनवे नमः इति हृदये रुद्ररूपाय नमः शिरसे स्वाहा वायुसुतायेति शिखायै वषट् अग्निगर्भाय नमः कवचाय हुं रामदूताय नमः नेत्रत्रयाय वषट् ब्रह्मास्त्रस्तम्भनायेति अस्त्राय फट् ध्यानं ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतां प्राच्यां वज्रतनुः पातु आग्नेयामग्निनाजितः याम्यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैररित्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः मन्त्रः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णौ पात्विप्रकरणस्यास् तथाक्षिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाग्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजिनः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखान्नखायुधः पातु कङ्किनी भञ्जतस्तनौ वक्षः पात्वस्म वक्षघ्नो महोदरहरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरू पात्वहितस्योरु
भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाभयध्वंसी रोमकूपानि पातु मे अह्निपात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायानीय दत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामिह मुनीश्वर हनुमद्देवाय नमः। अथ श्री गंगा स्तोत्रम् श्वेतचम्पकवर्णाभां गंगां पापप्रणाशिनीं कृष्णविग्रहसम्भूतां कृष्णतुल्यां परां सतीं वह्निशुद्धांशुकाधानां रत्नभूषणभूषितां शरत्पूर्णेन्दुशतक प्रभाजुष्टकलेवराम् ईषद्धासप्रसन्नास्यां शश्वत्सुस्थिरयौवनां नारायणप्रियां शान्तां सत्सौभाग्यसमन्वितां बिभ्रतीं कबरीभारं मालतीमाल्यसंयुतां सिन्दूरबिन्दुललितां सार्धं चन्दनबिन्दुभिः कस्तूरीपत्रकं गण्डे नानाचित्रसमन्वितं पक्वबिम्बसमानैक चार्वोष्ठपुटमुत्तमं मुक्तापङ्क्तिप्रभाजुष्ट दन्तपङ्क्तिमनोहरां सुचारुवक्रनयनां शकटाक्षमनोरमां कठिनं श्रीफलाकारं स्तनयुग्मं च बिभ्रतीं बृहच्छ्रोणीं सुकठिनां रम्भास्तम्भपरिष्कृतां स्थलपद्मप्रभाजुष्ट पादपद्मयुगन्धरां रत्नाभरणसंयुक्तं कुङ्कुमाक्तं सयावकं देवेन्द्रमौलिमन्दार मकरन्दकणारुणं सुरसिद्धमुनीन्द्रादि दत्तार्घ्ये संयुतं सदा तपस्वी मौलिनिकर भ्रमरश्रेणिसंयुतं मुक्तिप्रदं मुमुक्षूणां कामिनां स्वर्गभोगदं वरां वरेण्यां वरदां भक्तानुग्रहकातरां श्रीविष्णोः पददात्रीं च भजे विष्णुपदीं सतीम्।